अथ 250 सर्गः। तम् दृष्ट्वा परमप्रीतो विश्वामित्रो महाबलः प्रणतो विनयाद्वीरो वसिष्ठम् जपताम् वरम्। स्वागतम् तव चेत्युक्तो वसिष्ठेन महात्मना। आसनम् चास्य भगवान् वसिष्ठो व्यादिदेशः। उपविष्टाय च तदा विश्वामित्राय धीमते यथा न्यायम् मुनिवरः फलमूलमुपाहरत्। प्रतिगृह्यतु ताम् पूजाम् वसिष्ठाद्राजसत्तमः। तपोऽग्निहोत्रशिष्येषु कुशलम् पर्यपृच्छत। विश्वामित्रो महातेजा वनस्पतिगणे तदा सर्वत्र कुशलम् प्राह वसिष्ठो राजसत्तमम्। सुखोपविष्टम् राजानम् विश्वामित्रम् महातपाः पप्रच्छ जपताम् श्रेष्ठो वसिष्ठो ब्रह्मणः सुतः। कच्चित्ते कुशलम् राजन् कच्चिद्धर्मेण रञ्जयन्। प्रजाः पालयसे राजन् राजवृत्तेन धार्मिका। कच्चित्ते सम्भृता भृत्याः कच्चित् तिष्ठन्ति शासने। कच्चित्ते विजिताः सर्वे रिपवो रिपुसूदना। कच्चिद्बलेषु कोशेषु मित्रेषु च परन्तप। कुशलम् तेन रव्याघ्रपुत्रपौत्रे तथा नघा। सर्वत्र कुशलम् राजा वसिष्ठम् प्रत्युदाहरत्। विश्वामित्रो महातेजा वसिष्ठम् विनयान्वितम् कृत्वा तौ सुचिरम् कालम् धर्मिष्ठौ ताः कथास्तदा। मुदा परमया युक्तौ प्रीयेताम् तौ परस्परम्। ततो वसिष्ठो भगवान् कथाम् ते रघुनन्दन। विश्वामित्रमिदम् वाक्यमुवाच प्रहसन्निव। आतिथ्यम् कर्तुमिच्छामि बलस्यास्य महाबला। तव चैवाप्रमेयस्य यथार्हम् सम्प्रतीच्छ मे। सत्क्रियाम् हि भवानेताम् प्रतीच्छतु मया कृताम्। राजंस्त्वमतिथिः श्रेष्ठः पूजनीयः प्रयत्नतः। एवमुक्तो वसिष्ठेन विश्वामित्रो महामतिः। कृतमित्यब्रवीद्राजा पूजावाक्येन मे त्वया। फलमूलेन भगवन् विद्यते यत्तवाश्रमे। पाद्येन च मनीयेन भगवद्दर्शनेन च। सर्वथा च महाप्राज्ञपूजार्हेण सुपूजितः। नमस्तेऽस्तु गमिष्यामि मैत्रेणेक्षस्व चक्षुषा। एवम् ब्रुवन्तम् राजानम् वसिष्ठम् पुनरेव हि यमन्त्रयत धर्मात्मा पुनः पुनरुदारधीः। बाढमित्येव गाधेयो वसिष्ठम् प्रत्युवाचः। यथा प्रियम् भगवतस्तथास्तु मुनिपुङ्गव। एवमुक्तस्तथा तेन वसिष्ठो जपताम् वरः। आजुहाव ततः प्रीतः कल्माशीम् धूतकल्मषाम्। एह्येहि शबले क्षिप्रम् शृणु चापि वचो मम। सबलस्यास्य राजर्षेः कर्तुम् व्यवसितोऽस्म्यहम्। भोजनेन महार्हेण सत्कारम् संविधत्स्व मे। यस्य यस्य यथा कामम् षड्रसेष्वभिपूजितम् तत्सर्वम् कामधुग्दिव्ये अभिवर्षकृते मम। रसेनान्नेन पानेन लेह्य चोष्येण संयुतम्। अन्नानान्निचयम् सर्वम् सृजस्व शबले त्वरा। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 250 सर्गः।